नमस्कारः, स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ताप्रसारणे। अहमस्मि ऋषिराजपाठकः। सम्प्रति अद्यतनवार्ताः। स्थावरसम्पद्व्यापारिणाम् अप्रतिहतकार्यजातं नियन्तुं महत्वाधायि प्रयासरूपेण नरेन्द्रमोदीप्रशासनेन स्थावरसम्पन्नियमनविकासविधेयके संशोधनानि सम्मतानि। केन्द्रीयमन्त्रिपरिषदा केन्द्रशासनिककार्मिकाणां कृते वर्तमानवर्षे जनवरीमासारम्भात् प्रभृति महार्घताधितेये प्रतिशतं षण्मितावृद्धिः अभिसम्मता। देशे संरचना जातस्य भूरिशो विकासार्थं केन्द्रीयमन्त्रिपरिषदा तमिलनाडूत्तरप्रदेशयोः सार्धचतुश्शत किलोमीटर विस्तीर्णानां राष्ट्रियमहामार्गाणाम् आकारवर्धनाय सम्मतं। तदर्थञ्च पञ्चनवत्यर्बुदरूप्यकात्मको व्ययराशिरपि सम्मतः। औषधिनिर्माणसमवायद्वये एकचत्वारिंशद् अर्बुदरूप्यकात्मकाः वैदेशिकसंस्थागतनिवेशाः अपि तत्र अभिसम्मताः। वित्तीयसमावेशविषयके अपरस्मिन् पदक्रमे प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य नवदिल्ल्यां मुद्रा इति नामधेयस्य सूक्ष्मैकांशपुनर्वित्तसाहाय्याभिकरणस्य शुभारम्भो विधीयते। बैङ्कमिदं 200 अर्बुदरूप्यकात्मकपुञ्जीपूर्वकं 30 अर्बुदरूप्यकात्मकं च ऋणाश्वासिनिधिमादाय संस्थाप्यते। सांविधानिकविधिप्रवर्तनपुरस्सरं संस्थाप्यमानम् इदं बैङ्कं सूक्ष्मलघूद्यमरतेभ्यः उद्यमिभ्यः पुनर्वित्तीयसाहाय्यम् उपपादयितुं तेषां च विकासार्थं व्यवहरिष्यते। उत्तरप्रदेशे प्रत्यग्रं दुरापन्नेन अकालवृष्टिकरकापातेन अतितरां दुष्प्रभावितकृषकेभ्यः केन्द्रीयमन्त्रिणः नितिनगडकरीवर्यस्य नेतृत्वयुतेन एकेन उच्चस्तरीयवृन्देन सर्वविधसाहाय्यम् आश्वासितम्। आगरा, अलीगढ़, मेरठ स्थलेषु सर्वेक्षणानन्तरं श्रीनितिनगडकरी व्यज्ञापयत् यत् सद्यस्तनप्रतिकूलजलवायुकारणात् कृषकाः अतिशयं दुष्प्रभाविताः। केन्द्रीयेण अमुना वृन्देन स्वीयसमीक्षाविवरणम् अद्य प्रधानमन्त्रिणे समर्पयिष्यते। अत्रान्तरे कृषिमन्त्री राधामोहनसिंहः नवदिल्ल्यां व्यज्ञापयत् यद्देशे असामयिकवृष्टिकारणात् प्रवर्तमानशस्यर्थौ गोधूमोत्पादने प्रतिशतं 4-5 अपचितिः आशङ्क्यते। संस्कृतभाषां सुगमवैज्ञानिकपद्धत्या अधिगन्तुम् अद्यत्वे वाराणस्याम् एका सङ्गोष्ठी समायोज्यते। तत्र हि नानादेशेभ्यः समवेताः संस्कृतानुरागिणः सहभागम् आवहन्ति। एतद्विषयकं भूयो विवरणम्। संस्कृतभाषा सामान्यतया कण्ठस्थीकरणभाषा इव अवगम्यते, परन्तु उत्तरप्रदेशे वाराणस्यां शिवालास्थेन वाग्योगचेतनापीठेन कण्ठस्थीकरणं विनैव सुबोधवैज्ञानिकरीत्या संस्कृतभाषाप्रशिक्षणार्थं साम्प्रतम् एका अन्ताराष्ट्रियसङ्गोष्ठी समायोज्यते। सङ्गोष्ठ्यामस्यां रूस्, बेलारूस्, जर्मनी, युक्रेन् प्रभृतीनाम् उत्तरैशियाखण्डस्य नानादेशानां संस्कृतप्रणयिनः सहभागित्वं निर्वहन्ति। इसी पद्धति पर संपूर्ण संस्कृत का महल खड़ा हुआ है और छात्र अपने आप उच्चारण के द्वारा इसको परिवर्तित करते रहते हैं। इसकी जो राइटिंग है वह है मैथमेटिकल वे में है, गणितीय पद्धति में है, और इसका उच्चारण है वो सांगीतिक उच्चारण है, संगीत की तरह उच्चारण होता है। आज एक मात्रा है उसमें एक बीट होगा, दो मात्रा है तो दो बीट होगा, इस प्रकार से वह तालबद्ध क्रम से उच्चारण होता है। कर्मण्यवाधिकारस्ते मा फलषु कदाचन मा कर्म फलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि। संस्कृतं नाम विश्वस्य प्राचीनतमा भाषा। सनातनसंस्कृतेः अवगमार्थम् अद्यत्वेऽपि भाषेयं महत्वाधायिनी। एप्रिल् मासे द्वितीयदिनाङ्कात् आरभ्य द्वादशदिनाङ्कं यावत् वाराणस्यां प्रवर्तमाना इयमान्ताराष्ट्रियसङ्गोष्ठी संस्कृतभाषानुरागिभ्यः लाभकरी सेत्स्यति। वार्ताकक्षीयविवरणं डीडी न्यूस्। यमनदेशात् भारतीयनागरिकाणां प्रत्यावर्तनविषयकं बहुसंस्थासंवलितम् ऐतिहासिकं राहतनामधेयम् अभियानम् अद्य विरमते।
विदेश व्यवहार मंत्रालयस्य प्रवक्ता सैयद अकबरुद्दीनः व्यज्ञापयत् यत् साम्प्रतमपि यदि कश्चित् जनः यमन देशात् निष्क्रमणम् ईहते तेन भारतीयाधिकारिभिः सम्पर्कः साधितव्यः इति वृत्तं सर्वत्र सूचनीयम्। सम्यक्तया समन्वितेऽस्मिन्नभियाने भारतीयान् अतिरिच्य कतिपयेतरदेशैरपि स्वीयनागरिकाणां प्रत्यावर्तनाय भारतं सम्प्रार्थितम्। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ताप्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनः समागमिष्यामः। भवेत्तावत् शुभं मङ्गलम्।